तस्मारंगमामवो यस्य क्षयाय जिन्मथा। ओम सपरिवाराय श्रीमते विश्वक्सेनाय नमः। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। दुराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां दामिहोपह्वये श्रियम्। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। सपरिवाराय श्रीमते विश्वक्सेनाय नमः। ओम सूत्रवत्या समेताय नमः। सर्वपालकाय नमः। ओम मणिकुण्डलधराय नमः। ओम करिवक्त्राय नमः। ओम सर्वशास्त्रार्थतत्त्वज्ञाय नमः। ओम समस्तपरिवाराय श्रीमते विश्वक्सेनाय नमः। कविगो सम्राजमतिथिञ्जनानामासन्नापात्रञ्जनयन्त देवाः। पशुगुश्च मह्यमावह जीवनं च दिशो दिशा। सविदुः प्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामादने। उत्तरापोषणं समर्पयामि पादौ प्रक्षालयामि। ओम पृथिव्या सप्तधामभिः गोविन्द। कामश्वम्बुरसञ्जगद अबिभ्रदग्न आगहि श्रिया मा परिपादय। जय तन्नः शान्तः प्रचोदयात्।
समर्पयामि औपचारिकस्नानं समर्पयामि आचमनीयं समर्पयामि दुराधर्षा नित्यपुष्टाङ्गरेषणीम् ईश्वरीं सर्वभूतानां दामिहो भक्वये श्रिय स्वैः पूजयामि ॐ नारायणाय नमः ॐ गोविन्दाय नमः मधुसूदनाय नमः वामनाय नमः ऋषिकेशाय नमः दामोदराय नमः वासुदेवाय नमः अनिरुद्धाय नमः अधोक्षजाय नमः अच्युताय नमः उपेन्द्राय नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि धूपमाग्रापयामि ॐ मूर्धानं दिवो अरतिं पृथिव्यामेश्वरमृताय जातमग्निं कमतिभिञ्जनानामासन्नापातञ्जनेन्द्रदेवाः दीपं सन्दर्शयामि धूपदीपान्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यं समर्पयामि ॐ देवस्य द्वादशविधः प्रसवे अश्विनोर्बाहुभ्यां पूष्णहस्ताभ्यामाददे मध्ये मध्ये पानीयं समर्पयामि उत्तराभूषणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि गोविन्द अतो देवा बन्धुनो यदो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः मलनीराजनदीपं सन्दर्शयामि मानो हि गुंसेज्जातवेदो गामस्वम्बुरसञ्जगत् अबिभ्रदग्नागः श्रियामा परिपादय गोविन्द तन्नो विष्णुः प्रचोदयात् आवाहितदेवताः सुप्रीताः सुप्रसन्ना वरदा भवन्तु उत्तरे शुभकर्मण्य विघ्नमस्तु नारायणे प्रवर्तन्ते नारायणे प्रवीर्यते
शिवश्च नारायणः शक्रश्च नारायणः पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदं सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देवदेवो नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो वै नारायणस्याष्टाक्षरं पदमध्येति अनवप्रवत्सर्वमायुरेति विन्दते प्राजापत्यं राजस्वनं गोपत्यं गोविन्दा ततो मृतत्वमश्नुते ततो मृतत्वमश्नुवनिति य एवं वेद प्रत्यगान्तं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार नकार इति तानेकधा समर्थस्तदेततोमिति यमुक्त्वा मुच्यते योगी जन्मसंसारबन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनम् तस्मात् तदिदमन्मात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनः सर्वभूतस्थमेकं नारायणं कारणरूपमकारणपरब्रह्म एतदथर्वशिरो यो धीरे गोविन्दा प्रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति माध्यन्दिनमादित्याभिमुखो धीयानः पञ्चवातकोपवातकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् सः भवतु सः नो भुनक्तु सः वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ
विक्रमाणस्त्रेधोरुगायो विष्णोर्ललाटमसि विष्णो पृष्ठमसि विष्णोष्णत्रे स्थो विष्णो सूरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमभिपातो अस्यां नरो यत्र देवजगो वदन्ति गुरुग्रामस्य स निबन्धुरित्वा विष्णो पदे परमे मध्वा उत्सः प्रतद्विष्णुपदे वीर्याय मृगो भीमकुटरो गिरिष्ठाः यस्योरुषु त्रिषु विक्रमणेषु अभिक्षयन्ति भुवनानि विश्वाः परो मात्रजानुवाबुधाः न देव हित्वां वष्णुवन्ति उभे देवै चतुर्चरं महित्वा अतो देवान्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे फलम् समूढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदामाभ्यः ततो धर्माणि धारयन् विष्णो कर्माणि पश्यन् गोविन्दा विष्णो कर्मशरयतो व्रतानि वस्पशे इन्द्रस्य युज्यस्सखा प्रागो विपन्यवोगा ध्रुवां सत्सन्धरे विष्णोर्यत्परमं पदम् पर्याप्त्यान्तरायाय सर्वस्तोत्रस्य नित्यै सर्वमेव तेनाप्नोति सर्वं जयति ॐ शान्ति शान्ति शान्तिः सहस्रशतं हृदयं चाप्यथोमुखम् अथो निष्ट्यादिवस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालामालाकुलङ्घ्राति विश्वस्यायतनं महत् सन्दर्भं शिलाविस्तुलं भक्त्या कोशसन्निभम् तस्यान्ते सुशिखरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महाज्ञर्विश्वाचिर्विश्वतोमुखः सोऽग्रबुद्धिपदं तिष्ठं नारदकविः
భట్టమంగళవాద్య గోవింద గోవింద ఓం నిర్ధారంలో అరసింధ్యాదమగ్న్యో కవిగమ సమ్రాజమతి సంజనామాసన్నాపాతంజరేంద్రదేవా ధూరసధోర్వధోర్వందన్ధోర్వదయోస్మాన్ధోర్వదుదం ధోర్వయం వయం ధోర్వామస్తం దేవానామసే గోవింద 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 ఏడుకొండలవాడ వెంకటరమణ గోవింద ఓం సహస్రశీర్ష పురుష సహస్రాక్ష సహస్రపాద సభూమిం విశ్వతో భృత్వా అత్యధిష్టంతశాంగులం పురుష ఏవేదకం సర్వం యశ్రోతి యశ్చ భవ్యం ఉదామృతత్వద్వేషానః యదన్నేనాతిరోహతి ఏతావానస్య మహిమా అతోऽధ్యాయాకృష్ణపూరుషः పాదోస్య విశ్వాభూతాని త్రిపాదస్యామృతం దివి త్రిపాదోర్ధ్వదే పురుషः పాదోస్యేహావదాత్మనः ततो विश्वं व्यक्रामत् साधनानुगमे अभि तस्मात् विराडजायत विराजो अधिपुरुषः सजातो अत्यरिष्यत पश्चात्तो विमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत उदन्तो अस्यासीराज्यम् ग्रीष्मयुद्धशरद्धविः सप्तास्यासन्तरिधयः त्रिसप्तसमितकृताः देवायज्ञं तन्वानाः अवर्धन् पुरुषं पशुं संयज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्याऋषयश्चये तस्माद्यज्ञात् सर्वभूतः सम्भृतं पृषदाद्यं पशुवदस्तागर्दग्रेवायव्यान् अरण्यां ग्राम्याश्रये तस्मात्